अपवित्र पवित्रो वाह सर्वावस्था अंगतो विवाह पुंडरीकाक्षं स्वाक्याभ्यन्तरं शुचिः पुंडरीकाक्षाय नमः। ओम हस्तं रक्षाल्या आजम्या केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारदकुम्भाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधिना ब्रह्मकर्मसमारभे। ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यं ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। होमापोज्योतिरसमृतं ब्रह्म भूर्भुवस्सुवरों यजमानस्योपात्ता समस्तदुर्दक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभनमुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयप्रार्धे श्वेतवराहकल्पे वैवस्वतनोन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्य प्रदेशे कृष्णा गोदावरयोर्मध्य प्रदेशे भगवतालये लक्ष्मी निवास गृहे समस्तदेवता ब्राह्मण हरिहर गुरुजनसन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये विशेषतः विश्वावसुनाम संवत्सरे उत्तरायणे ऋषिर्ऋतौ फाल्गुनमासे शुक्लपक्षे पौर्णमायां तिथौ भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषनिष्ठायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य सांकृत्य सगोत्रोद्भवस्य शिवरामकृष्णशास्त्रीनामधेयस्य तद्धर्मपत्नी समेतस्य राधानामधेवत्याः सांकृत्य सगोत्रोद्भवस्य सुब्रह्मण्यशर्मनामधेयस्य तद्धर्मपत्नी समेतस्य साई मंजुषानामधेवत्याः सांकृत्य सगोत्रोद्भवस्य विष्णुप्रसादशर्मनामधेयस्य सहकुटुम्बानां काश्यपसगोत्रोद्भवस्य वेङ्कटरामब्रह्मण्यशर्मनामधेयस्य तद्धर्मपत्नी समेतस्य श्रावणी नामधेवत्याः कौण्डिन्यसगोत्रोद्भवस्य सुरेन्द्रनामधेयस्य तद्धर्मपत्नी अनूषा नामधेवत्याः काश्यपसगोत्रोद्भवस्य श्रवणकार्तिकेय शर्मनामधेयस्य शूलालगोत्रोद्भवस्य श्रीनाथनामधेयस्य श्रीलक्ष्मीनामधेवत्याः वेकल्लगोत्रोद्भवस्य अरुणकुमारनामधेयस्य नागलक्ष्मीनामधेवत्याः नन्दसायिनामधेवत्याः पशुमनेलगोत्रोद्भवस्य नागचैतन्यनामधेयस्य सरस्वतीनामधेवत्याः मुनिगोलगोत्रोद्भवस्य सामशिवरावनामधेयस्य पुष्पराणीनामधेवत्याः मुनिगोलगोत्रोद्भवस्य दिवाकरनामधेयस्य झांसीनामधेवत्याः जनकनेनगोत्रोद्भवस्य षण्मुखसत्यकुमारनामधेयस्य मौनिकानामधेवत्याः पोगनोल्लगोत्रोद्भवस्य मनोहरनामधेयस्य पोगण्डिगोत्रोद्भवस्य मुरलीकृष्णचैतन्यनामधेयस्य उदयचन्द्रनामधेयस्य अयवार्लगोत्रोद्भवस्य सोनुबाबुनामधेयस्य ऐश्वर्यनामधेवत्याः वल्लट्लगोत्रोद्भवस्य वीरयनामधेयस्य मल्लेश्वरनामधेवत्याः पत्तनिलगोत्रोद्भवस्य प्रभाकररावनामधेयस्य सरस्वतीनामधेवत्याः कश्यपब्रह्मर्षिगोत्रोद्भवस्य वेङ्कटलक्ष्मीनरसिंहाचार्यनामधेयस्य नागमणिनामधेवत्याः पेरन्द्रगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य नरसम्मनामधेवत्याः हरजसगोत्रोद्भवस्य वेङ्कटश्रीरामचन्द्र श्रीवल्लिनामधेयस्य हरजसगोत्रोद्भवस्य श्रीसूर्यनागदुर्गवै श्री दुर्गानामधेवत्याः श्रीवैष्णवीनामधेवत्याः हरजसगोत्रोद्भवस्य ओम अविनाशादिशय व्याघ्र सत्य श्रीनिवासनामधेयस्य इनिगण्डिगोत्रोद्भवस्य शोभन्माधवीनामधेवत्याः काशीगोत्रोद्भवस्य लावण्यनामधेयस्य विपुलशतगोत्रोद्भवस्य मधुचन्द्रनामधेवत्याः रत्नसगोत्रोद्भवस्य सीतारामनामधेयस्य कार्णवसगोत्रोद्भवस्य चैतन्यसायिनामधेयस्य नागश्राव्यनामधेवत्याः काशीगोत्रोद्भवस्य अखिलानामधेवत्याः भार्गवीनामधेवत्याः सहकुटुम्बानां
आयुष्याभिवृद्ध्यर्थं धर्मार्थ श्रीमान् श्रीमतः गोत्रोद्भवस्य काश्यप गोत्रोद्भवस्य सीताराम शर्मनामधेयस्य धर्मपत्नीमेतस्य काश्यप गोत्रोद्भवस्य साईतेज नामधेयवत्या नामधेयस्य धर्मपत्नीमेतस्य हरिदास गोत्रोद्भवस्य शिवादित्य नामधेयस्य सह कुटुम्बानां श्रीवान् श्रीमतः हरिदास गोत्रोद्भवस्य रवि शर्मा नामधेयस्य धर्मपत्नीमेतस्य सह कुटुम्बानां हरिदास गोत्रोद्भवस्य संतोष नामधेयस्य सह कुटुम्बानां आयुष्याभिवृद्ध्यर्थं अक्षन्तल गोत्रोद्भवस्य पापानि लक्ष्मीपति वेंकटेश नामधेयस्य तद्धर्मपत्नी समेतस्य शिवपार्वती नामधेयवत्याः तत्कुमारस्य रयान्पति नामधेयस्य सह कुटुम्बानां आयुष्याभिवृद्ध्यर्थं श्रीमतः गोत्रोद्भवस्य पानपुल गोत्रोद्भवस्य श्रीमानसा नामधेयस्य साई विघ्नेश नामधेयस्य एकांबरी नामधेयवत्याः सह कुटुम्बानां श्रीमान् श्रीमतः गोत्रोद्भवस्य पेंजर्ल गोत्रोद्भवस्य नरेश कुमार नामधेयस्य सह कुटुम्बानां आयुष्याभिवृद्ध्यर्थं गौतम गोत्रोद्भवस्य रवि नामधेयस्य धर्मपत्नीमेतस्य पार्वती नामधेयवत्याः आयुष्याभिवृद्ध्यर्थं सर्वेषां भक्तजनानां नानागोत्राणां नानानामधेयानाम् आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थप्रसिद्ध्यर्थं मनोवाञ्छाप्रसिद्ध्यर्थं राजद्वारे राजमुखे दिग्विजितासिद्ध्यर्थं यथाशक्ति यजमानस्य जातकरीत्या जन्मलग्नवशात् नामलग्नवशात् जन्मांशवशात् नामांशवशात् अंगग्रहवशात् भावग्रहवशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः तैस्तैः क्रियमाण करिष्यमाण वर्तमान वर्तिष्यमान आगामि सकल दोष परिहारार्थं यजमानस्य गृहे अलक्ष्मी परिहार द्वारा स्थिरलक्ष्मी नित्य निवासित्यर्थं यजमानस्य विद्या उद्योग व्यापार व्यवसाय विषयेषु अत्युन्नताधिकार योग्यता फलसिद्ध्यर्थं यजमानस्य अस्मिन् दिने केतुग्रस्त चंद्रग्रहण महापर्व समये यजमानस्य आचरिता यजमानस्य आयुष्याभिवृद्ध्यर्थं यथाशक्ति सस्यश्यामलार्थं चित्कलारोप शक्ति समृद्ध्यर्थं निरंतरानुष्ठान संपत् समृद्ध्यर्थं सकल संपत् प्राप्त्यर्थं चंद्रग्रहण सूचित पूर्व फल्गुनी नक्षत्र युक्त सिंह राश्योपादिता सर्वारिष्ट परिहार द्वारा आयुष्याभिवृद्ध्यर्थं च ग्रहोपादित सर्वविध समस्त दोष शांत्यर्थं ग्रहण काले आदित्यादि नवग्रह देवता प्रीत्यर्थं आदित्यादि नवग्रह देवता यथाशक्ति आराधना जपानन्तरं आराधना पूर्वक अभिषेकार्चनाख्यं कर्म कारयिष्ये योधावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्योत्पतिभ्यश्च वो नमः व्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः गुणाभ्यस्त्रिकोमदेभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सदिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो वित्तरूपेभ्यश्च वो नमो नमः महाभ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः स्तक्षभ्योर्धकारेभ्यश्च वो नमो नमः क्लाभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः वैदिकभ्यो धन्वगभ्यश्च वो नमो नमः मृगयभ्यः पुनेभ्यश्च वो नमो नमः अर्थभ्यः कृतिभ्यश्च वो नमः नमो भवाय च रुद्रियाय च प्रथमाय नमः आदवे राजराज नमः शीघ्रियाय दीप्याय नमः ऊर्म्याय च त्वन्याय नमः स्वदस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च प्रजाय च नमः मध्यमाय च प्रगल्भाय च नमो च कन्याय च पुत्र्याय नमः सोभ्याय प्रधर्याय आधत्येन रजसा वर्तमानो निवेदयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवोजादिभुवनाय पश्यन्नो अग्निमिन्दोतं वृणीमहे अवतारं विश्ववेदसं अस्य यज्ञस्य सुकृतम् अद्रुद्राय प्रदेशे नेडुष्टमाय दव्यसे होते मदन्तमगो हृदये अधिदेवमानस्य अधिदेवता प्रत्ययदेवता सहिता
सूर्यग्रह प्रसादेन आरोग्यता सिद्धिरस्तु ओम आप्याय सुतमे देवी प्रदस्त्वमवृष्णियो भवावाजस्य संगधे अप्सुमे सोमो प्रवीरंतर विश्वानि भेजा इंच विश्वशंभो भूमापस्य विश्वभेदी गौरी मिमायुर्लाद क्षत्रियकपदे दुपदे साधुपदे अष्टापदे नवपदे भोगे सहस्राक्षरा परमे व्योमन्न ओम भवस्वः यजमानस्य अधिप्रत्यय देवता सहित चंद्रग्रह प्रसादेन मनःपीडोपशान्तिरस्तु तथास्तु अग्निर्मूर्धा पृथिव्या अयम् अपागो रेतागो सिदिन्वति स्योनाभृवाक्षरा निवेशनी यच्छानसर्वप्रधा क्षेत्रस्य वदनावयगो हितेने वदयामसि यावश्वं बोधयत्वासनो मुरातीदृशे ओम भवस्वः यजमानस्य अधिप्रत्यय देवता सहित अंगारकग्रह प्रसादेन रोग ऋण पीडोपशान्तिरस्तु तथास्तु उद्बुद्ध्य स्वाग्रे प्रजायुक्तेन विष्टापूर्ते अगोहृदे धामयञ्च पुनः कृण्वग्रस्वापितरङ्गिवान्वादागुंसे त्वयिदन्तु नेतम् इदं विक्रमे त्रेधानदधे पदम् समूढमस्य भागुंसुरे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रभाग सभोमिं विश्वतो वृत्वान् ओम भवस्वः अधिप्रत्यय देवता सहित बुधग्रह प्रसादेन यजमानस्य बुद्धिपीडोपशान्तिरस्तु तथास्तु ओम बृहस्पत्यर्योरः विभाजिकृतमज्जनेषु यद्देव यश्चवदर्थ प्रजातस्माद्द्रविणन्धे चित्रम् ब्रह्मज्ञानं प्रथमं पुरस्तात् श्रीमदस्रुतो वेनावः स बुद्धिया उपमा अस्य विष्टास्ततस्तयो निमहुतस्त्युवः इन्द्रं वो वेत्तदस्पृहवामहेतनेभ्यः अस्माकमस्तु केवलः ओम भूर्भुवस्सुवः अधिप्रत्यय देवता सहित यजमानस्य बृहस्पतिग्रह प्रसादेन यजमानस्य कुमारस्य कुमार्याः उन्नत विद्या प्राप्तिरस्तु तथास्तु शुक्रन्ते अन्यद्देहन्ते अन्यद्विषरूपे हरित्योरिभासि विश्वाहि माया अवधिस्पदावो भद्रादे पूजन्यराजसु इन्द्राणि मासुनानि निपटे मामस्रुवं नक्यस्य अपरञ्चन जलसामरते पतिः इन्द्रमर्त्वयपायिषो मञ्जुधागार्याते अयवस्तुतस्य तव प्रणीति तमसोरजन्मन्नाय वासन्ति कवयस्य यज्ञाः ओम भवस्वः अधिप्रत्यय देवता सहित यजमानस्य शुक्रग्रह प्रसादेन कलत्रपीडोपशान्तिरस्तु तथास्तु चमग्निरग्निभिष्टरश्चन्नस्तपतु सूर्यः संवादो रात्वरपावसुधः यमाय सोमगो सुनते यमाय जुहुताभिः यमगो यज्ञो गच्छत्यग्नितो तोरणकृतः प्रजापतेन त्वदेतान् यन्यो विश्वा जातानि परिताव भूव यत्कामास्ते दोमस्तन्नो स्वेदुष्यावतयोरयीनाम् यजमानस्य ओम भवस्वः अधिप्रत्यय देवता सहित श्रेष्ठग्रह प्रसादेन यजमानस्य प्राणपीडोपशान्तिरस्तु तथास्तु ओम कयाश्चित्रा भवदोति सदावृतस्सखा कयादिदृष्टया कृता अयं गौ प्रश्नरक्रमेदसनं मातरं पुनः प्रियंसुरः नमोऽस्तुतेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ओम भूर्भुवस्सुवः यजमानस्य अधिप्रत्यय देवता सहित राहुग्रह प्रसादेन सर्पपीडोपशान्तिरस्तु राहुग्रह प्रसाद सिद्धिरस्तु रास्तु केतुं गृह्णन्न केतवेपेशो पर्यापेशुषे समुषद्भिर्जायथा सचित्राजित्रं द्युतियन्तमग्ने चित्राक्षात्रयतुं योधा चन्द्रं इन्दुर्वीरं बृहन्तं चन्द्रेन्द्राभिर्गुणते पुष्पा ब्रह्मा देवानां पदवीकवीनां मृगाणां चेनायुधा नागस्वदुर्गुणा नागोसो पवित्रमत्के द्रेवन्नो यजमानस्य अधिप्रत्यय देवता सहिता केतुगण प्रसादेन यजमानस्य ज्ञानपीडोपशान्तिरस्तु तथास्तु पूर्णा पश्चात् पूर्णा पुरस्तात् उन्मध्यतः पौर्णमासीति गाया तस्यां देवा अधिसंवसन्तः
उत्तमेनाकयमादयन्ताम् पृथिवी सुवर्चायुवतिः सजोषा पौर्णमास्युतगाक्षोभमाना आप्यायन्ते तु रेतानि विश्वा उरुन्दुहा यजमानाय यज्ञो यजमानस्य विशेषतः केतुग्रस्ता चन्द्रग्रहण दोष पीडा परिहार सिद्धिरस्तु यजमानस्य आदित्याय नवग्रह देवता शुभ एकादश स्थान फलावाप्तिरस्तु सुधास्तु आदित्याय नवग्रह देवतायै नमो नमः उद्धोदक स्नानं समर्पयामि स्नानानन्तरं वृद्ध आचमनीं समर्पयामि वस्त्रम् ओम सुमंगलीर्यं वधूरिमागो समेत वश्यता सौभाग्यमस्ति तत्त्वायाधा स्वप्रेतना वस्त्रयुक्तं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिरत्सायं पुरस्तात् आयुष्यमग्रियं मधुं शुभ्रयज्ञो विदमनमस्तेजः यज्ञोपवीतार्थे पुष्पं समर्पयामि गन्धद्वारां दुरादृशां नित्यपुष्टाङ्गरीषणीं ईश्वरीगुणभूतानां काम्योपक्वये श्रियं श्रीगन्धां धारयामि आयनेते परायणे दुर्वारोहन्तुष्मणीः हृदाश्च पुण्डरीकानसुन्दरस्य गृहाय मे हरिद्रादि कुङ्कुमविलेपं समर्पयामि अक्षतपुष्पैः पूजयामि ॐ बहुताः पितरो ये मघासो मनोजवदस्य कृतस्य कृत्याः येनो नक्षत्रे हवमागरिष्ठाभिर्यज्ञं प्रियदञ्जुषन्ताम् येनग्निदग्धाः एवं लोकं पितरः क्षयन्ति यागुश्च विद्मयागो जनप्रविद्मा मघासु यज्ञगो सुकृतञ्जुषन्ताम् गवाम्पति फल्गणे नाम चित्वम् अवर्यमन्वर्णमित्रचारो तन्त्वावयकोश नितारकोशनीनाम् जीवा जीवन्तमुपसंविषेम ये नेमा विश्वा भुवनानि संयुता यस्य देवा अनुसंयन्ति चेतः हर्यमाराजाजरस्तु विष्मान् फल्गुनीनां नभोरोदरीति श्रेष्ठो देवानां भगवो भगासि तत्त्वाविदुः फल्गुणेस्तस्य वित्तात् अस्मभ्यं क्षत्रमजरगो सुवीर्यं गोमदश्ववधुपसन्नु देहा भगो दाता भगैप्रदाता भगो देवी फल्गुनीराविवेश भगस्येत्तं प्रसवङ्गमेम यत्र देवैः सुधमादं वदेम महानक्षत्रजातकस्य उब्बानक्षत्रजातकस्य उत्तरा फल्गुनी नक्षत्रजातकस्य सिंहरासो जातायाः यजमानस्य आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु ग्रहण दोष पीडा परिहार सिद्धिरस्तु तथास्तु श्रेष्ठो देवानां भगवो भगासि तत्त्वाविदो फल्गुणेस्तस्य वित्तात् अस्मभ्यं क्षत्रमजरगो सुवीर्यं गोमदश्ववधुपसन्नु देहा भगो दाता भगैप्रदाता भगो देवी फल्गुणीराविवेश भगस्येत्तं प्रसवङ्गमेम यत्र देवैः सुधमादं वदेम आयातु देवस्य वितोपयातो हिरण्ययेन सुकृतार्थेन वाहनहस्तकौशभगं विद्मनापसं प्रयच्छन्तं वपुरिं पुण्यमच्छ हस्तप्रयच्छत्वमृतं वसीयः दक्षिणेन प्रतिगृह्णेम येनतो दातारमध्यसविता विधेय यो नो हस्ताय प्रसुवादियज्ञम् त्वष्टा नक्षत्रमध्ये चित्रां स्वभगोषसंयुवतिको रोचमाना निवेदयन्नमृतान्मर्त्यागुश्च रूपाणि विपुंसन् भुवनानि विश्वा तन्नस्त्वष्टादुचित्रा वितिष्ठां तन्नक्षत्रं प्रोरिदास्तु मह्यो तन्न प्रजां वीरवती गोसनोतो गोभिर्नोऽस्मै समनक्तो यज्ञो यजमानस्य उत्तरा नक्षत्रजातकस्य हस्ता नक्षत्रजातकस्य चित्ता नक्षत्रजातकस्य कन्या रासो जातायाः यजमानस्य आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु ग्रहण दोष पीडा परिहार सिद्धिरस्तु तथास्तु ओम तन्नो विश्वे उपृण्वन्तु देवाः तदषाढा अभिसंयन्तु यज्ञं तन्नक्षत्रं भवतां पशुभ्यः कसर्वश्चर्यजमानाय कल्पतां शुभ्रा कन्याय वतयः सुपेशसः
कर्मकृत सुकृतो वीर्यावती विश्वान् देवान् अविषा वर्धयन्ति षडाः कामुपयान्तु यज्ञो शृण्वन्ति श्रोणामृतस्य गोपान् पुण्यावस्यावृणो विवाचमो महीम् देवीम् विष्णुपत्नीम् मधुर्याम् प्रतीचीनेनागो अविषाय जामः यथा विष्णुर्गायो विचक्रमे महीम् दिवम् पृथिवीम् अन्तरिक्षम् तत्सोमेति श्रव इच्छमाना पुण्यग्श्लोकयजमानाय गृह्णवती अष्टो देवावसवः सोम्यासः चतस्रो देवीरजराश्रिष्ठाः एकम्बान्धृषु पुरस्तादो संवत्सरेण मृतग्रः स्वस्ति यज्ञन्नः पान्धवदवः पुरस्तादो दक्षिणतो भियन्तो श्रेष्ठाः पुण्यन्नक्षत्रभिदं विधाम मानो अरातिरघटको सागन्नो यजमानस्य उत्तराषाढा नक्षत्र जातकस्य श्रवणा नक्षत्र जातकस्य धनिष्ठा नक्षत्र जातकस्य मकर रासौ जातायाः यजमानस्य सकल कार्येषु दिग्विजयता सिद्धिद्वारा धननष्टदोषपीडा परिहार सिद्धिद्वारा ऋणबाधा निवृत्तिद्वारा ग्रहण दोषपीडा परिहार सिद्धिरस्तु देवावसवः सोम्यासः सहस्रो देवीरजराश्रिष्ठाः ते यज्ञम् पान्धृषः पुरस्तादो संवत्सरेण मृतग्रः स्वस्ति यज्ञन्नः पान्धवदवः पुरस्तादो दक्षिणतो भियन्तु श्रविष्ठाः पुण्यन्नक्षत्रभिसंविशाम मानो अरातिरघटको सागन्नो क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्रानागोषदभिजग्वजिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः ततगो सहस्राभेषजानि धत्तः यज्ञन्नो राजा वरुणोपयातो तन्नो विश्वे अभिसिञ्जन्तु देवाः तन्नो नक्षत्रगोषदभिजग्विषाणम् दीर्घमायुः प्रतिरभेषजानि अजेकपादगात् पुरस्तादो विश्वाभूतानि प्रतिमोदमानः तस्य देवाः प्रसंयन्ति सर्वे प्रोक्षपदासो अमृतस्य गोपाः विभ्राजमानस्य विधानमुग्रः आन्तरिक्षमदहदगन्ध्याम् अगम् सूर्यम् देवमजमेकपादम् प्रोक्षपदासो नयन्ति सर्वे यजमानस्य धनिष्ठा नक्षत्र जातकस्य शतभिषा नक्षत्र जातकस्य पूर्वा भाद्रा नक्षत्र जातकस्य कुंभरासो जातायाः मनः प्रशांत सिद्धिरस्तु भयान्दोलनिवारण सिद्धि द्वारा व्यापाराभिवृद्धि द्वारा उद्योगाभिवृद्धिरस्तु ग्रह दोष पीडा परिहार सिद्धिरस्तु तदास्तु ओम पुनर्नो देव्येति स्पृणोतु पुनर्वसो न पुनरेतान् यज्ञम् पुनर्नो देवाभियन्तु सर्वे पुनः पुनर्वो अविषाय जामः एवान देव्येति तिरनर्वा विश्वस्य भर्त्री जगतः प्रतिष्ठा पुनर्वसो अविषा वर्धयन्ति प्रियम् देवानामप्येतु पाथः बृहस्पतिः प्रथमम् जायमानः तिष्यन्नक्षत्रमभिसम्बभूव श्रेष्ठो देवानाम् पृतनादु जिष्णुः दिशो न सर्वाभयन्नोऽस्तु तिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेताम् द्वेषो भयम् कृणुताम् सुवीर्यस्य पतयस्यामा इदगो सर्पेभ्यो हविरस्तु दुष्टो आश्लेषा येषामनयन्तु चेतः ये अन्तरिक्षम् पृथिवीम् क्षयन्ति येन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवम् देवीमनुसञ्चरन्ति येषामाश्लेषामयन्ति कामो तेभ्यः सर्पेभ्यो मधुमज्जुहोमि यजमानस्य पूर्णवसु नक्षत्रजातकस्य पुष्यमी नक्षत्रजातकस्य आश्लेषा नक्षत्रजातकस्य कर्काटकराशो जातायाः यजमानस्य कार्येषु दिग्विजयता शुद्धिरस्तु यजमानस्य सकल कार्य आर्थिक बाधा निवृत्तिरस्तु तथास्तु यजमानस्य वैवाहिक जीवितस्य अन्योन्य योग्यता फलसिद्धिरस्तु तथास्तु यजमानस्य सत्सन्तान लोपलाभाप्तिरस्तु तथास्तु यजमानस्य ग्रहण दोष पीडा परिहार सिद्धिरस्तु तथास्तु
ఓం వాయుర్నక్షత్రमध्ये దృష్ట్యా రిక్మశృంగో వృషభోరోరువానః సమేరయన్ భువనామాపరిష్వా అపత్వేషాగం శృణోతామరాతీః తన్నో వాయుస్తు ధనుష్ట్యా శృణోతు తన్నక్షత్రం భోరిదాస్తు మఖ్యం తన్నో దేవాసో అనుజానంతు కామో యథా తరేమ దురితాని విశ్వా దూరమస్మచ్చత్రవోయంతు భీతాః ఇంద్రాగ్నే గృణతాం తద్విశాఖే తన్నో దేవానముదంతు యజ్ఞం పశ్చాత్ పురస్తాదభయన్నోస్తు నక్షత్రానామధిపత్ని విశాఖే శ్రేష్ఠాంద్రాగ్ని భువనస్య గోపో విశూదశత్రూనపబాధమానో అభక్షధన్నరతామదాతీన్ పూర్ణా పశ్చాదుత పూర్ణా పురస్తాదో ఉన్మధ్యతః పౌర్ణమాసీతిగాయ తస్యాం దేవారిదం వసంతః ఉత్తమేనాగయమాదయంతాం పృథివీ సువర్చాయుపతిः సజోషాః పూర్ణమాస్యుతగాక్షోభమానా ఆప్యాయంతే దురితాని విశ్వా పురుందుహాయ యజమానాయ యజ్ఞమో యజమానస్య స్వాతి నక్షత్ర జాతకస్య విశాఖా నక్షత్ర జాతకస్య అనురాధా నక్షత్ర జాతకస్య వృశ్చిక రాశో జాతాయాః యజమానస్య మానసిక ప్రశాంతత సిద్ధిరస్తు యజమానస్య ప్రయత్నేన సకల కార్య దిగ్విజయతా సిద్ధిరస్తు ధాస్తు యజమానస్య అత్య ఉన్నత కోటి లాభ ప్రాప్తిరస్తు ధాస్తు యజమానస్య సర్వేషాం భక్తజనానాం నానా గోత్రానాం నానా నామధేయానాం ఆయురారోగ్యైశ్వర్యాభివృద్ధి ద్వారా కేతుగ్రస్త చంద్రగ్రహణ దోష పీడా పరిహార సిద్ధిరస్తు తథాస్తు పూర్ణందధాతి మహర్యోధానీతి ఏకథా బ్రహ్మణోపహరతి ఏకథే యజమాన ఆయుస్తేజో దధాతి ఆనందకర్పూరమంగళవిరీరాజయామి శుద్ధ ఆచమనీయం సమర్పయామి రక్షాం ధారయామి దేవోల్ గ్రహదేవతకు జై జై ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మణో బ్రహ్మ శివో మే సదా శివో ఆదిత్యాయ నవగ్రహ దేవతాయ నమో నమః తపదిప్యజన పాదారవిందయో అవేదోక్త సువర్ణదేవ మంత్ర పుష్పాంజలిం సమర్పయామి ఆత్మ ప్రదక్షిణ నమస్కారాంజలిం సమర్పయామి అత్ర మాచ్ఛాదయామి నవరాభ్యాం విదయామి నృత్యంద్రయామి గీతం శ్రావయామి అశ్వానారోహయామి ఆందోళికానారోహయామి సమస్తరాజోపచార శక్త్యోపచార భక్త్యోపచార మంత్రోపచార పూజాన్ సమర్పయామి యస్య స్మృత్యాదినామోక్యాదవ పూజా క్రియాషు జనం సంపూర్ణదామ్యాది యజ్ఞో వందేతమచ్యుతం మంత్రహీనం భక్తిహీనం పరమేశ్వర యత్పూజితం మయా దేవ పరిపూర్ణందస్తే అనేన ధ్యాన ఆవాహనాది సర్వోపచార పూజేన భగవాన్ సర్వాత్మకా సర్వం శ్రీ ఆదిత్యాయ నవగ్రహ దేవతా సుప్రీతః సుప్రసన్నః వరదా భవంతు ఏక్షణో శ్రీ పరమేశ్వరార్పణమస్తు ప్రసాదయమానస్య శిరసాగృహ్ణామి సహస్రమాదేవి శతమూలాంకుర సర్వగో హర్తు మే పాపం దూర్వామస్తు ప్రణాశిని ఓం యజమానస్య మనస్సంకల్పిత ప్రసాద ఫలసిద్ధిరస్తు యజమానస్య సర్వేషాం గోత్రాభివృద్ధిరస్తు తథాస్తు యజమానస్య వంశాభివృద్ధిరస్తు తథాస్తు. విశేషంగా ఈరోజు కేతుగ్రస్త చంద్రగ్రహణం సందర్భంగా ఎంతో వైభవంగా లక్ష్మీ గణపతి పీఠంలో విశేషంగా అందరి యొక్క గోత్రనామాలు భక్తుల యొక్క గోత్రనామాలతో జపాలు, అదేవిధంగా నవగ్రహాలు 9 గ్రహాలకి కూడా అభిషేకము అర్చనా కార్యక్రమం ఎంతో వైభవపేతంగా జరిగింది. ఇదే విధంగా ఈ నెల 6వ తారీఖు మన యొక్క పీఠంలో సంకటహర చతుర్థి సందర్భంగా జీవితంలో అనేక అడ్డంకులు మీరు ఏమి చేసుకున్నా సరే కష్టాలన్నీ కూడా తొలగిపోవాలని చెప్పని, విజయం శాంతి కూరాలని చెప్పని, అదేవిధంగా గణపతి కృప వల్ల మీకు అందరికీ కూడా మీరు చేసేటువంటి ప్రతి కార్యంలో కూడా నిర్విఘ్నాలు జరగకుండా ఎంతో వైభవంగా మీరు అనుకున్నటువంటి కార్యక్రమాలన్నీ కూడా దిగ్విజయంగా పూర్తి అవ్వాలని చెప్పని ఆస్ట్రాలజీ పూజా సర్వీస్ గణేష్ జ్యోతిష్యాలయం లక్ష్మీ గణపతి పీఠంలో
విశేషంగా డాక్టర్ శ్రీ తమ్మల శివరామకృష్ణ శాస్త్రి గారి యొక్క ఆధ్వర్యంలో ఎంతో వైభవోపేతంగా నందిగామనందు లక్ష్మీ గణపతి పీఠంలో జ్యోతిర్విజ్ఞానం వారి యొక్క నేతృత్వంలో విశేషంగా సంకటహర గణపతికి అభిషేకము, అదేవిధంగా అష్టోత్తర శతనామ పూజా కార్యక్రమం కూడా ఉంటుంది. కావున ఆసక్తి కలిగినటువంటి భక్తులు, ఆర్థిక ఇబ్బందులతో బాధపడుతున్నటువంటి భక్తులు అందరూ కూడా వారిని సంప్రదించి వారి యొక్క అన్ని కూడా తెలుసుకొని ఆ రోజు ఆ యొక్క పూజా కార్యక్రమాన్ని అందరూ కూడా బుక్ చేసుకోవాల్సిందిగా కోరుతున్నాం. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మహీషాః గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకాః సమస్తాః సుఖినో భవంతు. కాలే వర్షతు పర్జన్యః పృథివీ సస్యశాలినీం దేశోऽयं క్షోభరహితో బ్రాహ్మణాः సంతు నిర్భయాః. అపుత్రాः పుత్రిణः సంతు పౌత్రిణः అధనాः సధనాः సంతు జీవంతు శరదాం శతం. ధర్మస్య విజయోస్తు అధర్మస్య నాశోస్తు ప్రాణిశుద్ధావనాస్తు విశ్వస్య కళ్యాణమస్తు. లోకాః సమస్తాః సుఖినో భవంతు.